भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा ताम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखाद् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत। तयेकधातु मुनयः प्रातर्हुतहुताग्नयः सत्कृतं सूतमासीनं पप्रचुर्इदमादरात्। ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यतीतानि धर्मशास्त्राणि यान्युत। यानि वेदविदां श्रेष्ठो भगवान् बादरायणः। अन्ये च मुनयः सूत परावरविधो विदुः। वेत्तत्वं सौम्य तत्सर्वं तत्त्वतस्तद् अनुग्रहात्। ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत। तत्र तत्राञ्जसा युष्मन् भवता यद्विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्न शंसितुमर्हसि। प्रायेणाल्पायुषः सव्य कलापस्मिन् युगे जनाः। मन्दासु मन्दमतयो मन्दभाग्याह्युपद्रुताः। भूरिनि भूरि कर्माणि श्रोतव्यानि विभागशः। अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया। ब्रूहि भद्राय भूतानां येनात्मा सुप्रसीदति। सूत जानासि भद्रं ते भगवान् सात्वतां पतिः। देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया। तन्न शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुम्। यस्यावतारो भूतानां क्षेमाय च भवाय च। आपन्न संसृतिं घोरां यन्नाम विवशो गृणन्। तत सद्यो विमुच्येत यद्विभेति स्वयं भयम्। यत्पादसंश्रया सूत मुनय प्रशमायनाः। सद्यः पुनन्त्युपस्पृष्टाः। स्वर्दुन्यापोऽनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेऽद्यकर्मणः शुद्धिकामो न शृणुयाद् यशः कलिमलापहम्। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्ददानानां लीलया ददतः कलाः। अताख्याहि हरेर्धीमन् अवतारकथाशुभाः लीला विदधतस्वैरम् ईश्वरस्यात्ममायया। वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे। कृतवान् किल कर्माणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः। कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः। त्वं न सन्दर्शितो दात्रा दुस्तरं निस्थितीर्षतां कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवम्। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठाम् अधुनोपेते धर्मकं शरणं गतः। हरिः ॐ तत्सत्।